ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता आर्धश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्यराधो भगेमान्धिजमुदवदन्नः भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवं तस्यामा उतेदानीं भगवन्तस्यामोतप्रपित्वमुतमध्ये अह्नाम् उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तस्यामा तन्त्वा भग सर्वयुज्जोहवीमिशनो भगपुर एता भवेह समध्वराजोषसो नमन्तदधिक्रावे वशुचये पदाय अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगुं सन्तमथा भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता आर्धश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्यराधो भगेमान्धिजमुदवदन्नः भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवं तस्यामा उतेदानीं भगवन्तस्यामोतप्रपित्वमुतमध्ये अह्नाम् उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तस्यामा तन्त्वा भग सर्वयुज्जोहवीमिशनो भगपुर एता भवेह समध्वराजोषसो नमन्तदधिक्रावे वशुचये पदाय अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगुं सन्तमथा भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता आर्धश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगेमान्धिजमुदवदन्नः। भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवन्तस्यामा। उतेदानीं भगवन्तस्यामोत प्रपित्व उत मध्ये अह्नाम्। उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा। भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तस्यामा। तन्त्वा भग सर्वयुज्जोहवीमिषनो भगपुर एता भवेह। समध्वराजोषसो नमन्तदधिक्रावे वशुचये पदाय। अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीस्तदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना। प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम। प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता। आर्धश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगेमान्धिजमुदवदन्नः। भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवन्तस्यामा। उतेदानीं भगवन्तस्यामोत प्रपित्व उत मध्ये अह्नाम्। उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा। भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तस्यामा। तन्त्वा भग सर्वयुज्जोहवीमिषनो भगपुर एता भवेह। समध्वराजोषसो नमन्तदधिक्रावे वशुचये पदाय। अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीस्तदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगुं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना। प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम। प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता। आर्धश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगेमान्धिजमुदवदन्नः। भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवन्तस्यामा। उतेदानीं भगवन्तस्यामोत प्रपित्व उत मध्ये अह्नाम्। उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा। भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तस्यामा। तं त्वा भग सर्वयुज्जोहवीमि स नो भग पुर एता भवेह। समध्वरायोषसो नमन्त दधिक्रावेव शुचये पदाय। अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम। प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता। आर्धश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगेमान्धिजमुदवदन्नः। भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवं तस्यामा। उतेदानीं भगवन्तस्यामोत उत मध्ये अह्नाम्। उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा। भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तस्यामा। तं त्वा भग सर्वयुज्जोहवीमि स नो भगपुर एता भवेह। समध्वरायोषसो नमन्त दधिक्रावेव शुचये पदाय। अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगुं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम। प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता। आर्धश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगेमान्धिजमुदवदन्नः। भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवं तस्यामा। उतेदानीं भगवन्तस्यामोत उत मध्ये अह्नाम्। उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा। भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तस्यामा। तं त्वा भग सर्वयुज्जोहवीमि स नो भगपुर एता भवेह। समध्वरायोषसो नमन्त दधिक्रावेव शुचये पदाय। अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता आर्धश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्यराधो भगेमान्धिजमुदवदन्नः भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवं तस्यामा उतेदानीं भगवन्तस्यामोत उत मध्ये अह्नाम् उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तस्यामा तन्त्वा भग सर्वयुज्जो हवीमिषनो भगपुर एता भवेह समध्वराजोषसो नमन्तदधिक्रावे वशुचये पदाय अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु अश्वावतीर्गोमतीर्न उषासो वीरवतीस्तदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगुं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता आर्धश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्यराधो भगेमान्धिजमुदवदन्नः भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवं तस्यामा उतेदानीं भगवन्तस्यामोत उत मध्ये अह्नाम् उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तस्यामा तन्त्वा भग सर्वयुज्जो हवीमिषनो भगपुर एता भवेह समध्वराजोषसो नमन्तदधिक्रावे वशुचये पदाय अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु अश्वावतीर्गोमतीर्न उषासो वीरवतीस्तदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगुं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना। प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रगुं हुवेम। प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता। आर्ध्वश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगेमान्धियमुदवदन्नः। भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवन्तस्यामा। उतेदानीं भगवन्तस्यामोत प्रपित्वमुत मध्ये अह्नाम्। उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा। भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तस्यामा। तन्त्वा भग सर्वयुज्जोहवीमिह नो भगपुर एता भवेह। समध्वरायोषसो नमन्तदधिक्रावे वशुचये पदाय। अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगुं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना। प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रगुं हुवेम। प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता। आर्ध्वश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगेमान्धियमुदवदन्नः। भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवन्तस्यामा। उतेदानीं भगवन्तस्यामोत प्रपित्वमुत मध्ये अह्नाम्। उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा। भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तस्यामा। तन्त्वा भग सर्वयुज्जोहवीमिह नो भगपुर एता भवेह। समध्वरायोषसो नमन्तदधिक्रावे वशुचये पदाय। अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगुं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना। प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रगुं हुवेम। प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता। आर्ध्वश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगेमान्धियमुदवदन्नः। भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवन्तस्यामा। उतेदानीं भगवन्तस्यामोत प्रपित्व उत मध्ये अह्नाम् उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा। भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तस्यामा। तन्त्वा भग सर्वयुज्जोहवीमिषनो भगपुर एता भवेह। समध्वराजोषसो नमन्तदधिक्रावे वशुचये पदाय। अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीस्तदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम। प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता। आर्धश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगेमान्धिजमुदवदन्नः। भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवं तस्यामा। उतेदानीं भगवन्तस्यामोत प्रपित्व उत मध्ये अह्नाम्। उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा। भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तस्यामा। तन्त्वा भग सर्वयुज्जोहवीमिषनो भगपुर एता भवेह। समध्वराजोषसो नमन्तदधिक्रावे वशुचये पदाय। अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीस्तदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगुं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम। प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता। आर्धश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगेमान्धिजमुदवदन्नः। भगप्रणो जनयगोभिरश्वैर्भगप्रणृभिर्नृवं तस्यामा। उतेदानीं भगवन्तस्यामोत प्रपित्व उत मध्ये अह्नाम्। उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा। भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तस्यामा। तन्त्वा भग सर्वयुज्जोहवीमिषनो भगपुर एता भवेह। समध्वराजोषसो नमन्तदधिक्रावे वशुचये पदाय। अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीस्तदमुच्छन्तु भद्राः। घृतं दुहाना विश्वतः प्रपीनायोऽयं पातस्वस्तिभिः सदा नः। यो माग्ने भागिनगं सन्तमथा भागं चिकीर्षति। अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। भाग्यदेवतायै नमः। ॐ।